हम इस पर्व को मनाने जा रहे हैं। बाबा को इन छोटे छोटे बच्चों की तरफ से मैं हैप्पी बर्थडे बोलता हूं। आज के इस प्रोग्राम के मुख्य गायक कलाकार होंगे श्रीमान Sikandar Sagar and party Ellenabad, Sunita Bagri and party Shri Ganganagar व रिया शर्मा एंड पार्टी सिरसा। ये आज के इस प्रोग्राम के मुख्य गायक कलाकार रहेंगे। जगह भी भाई लोग ये रास्ते में खड़े हैं, आओ मेरी गुजारिश है आप अपनी जगह बैठ जाओ, बाद में जगह कौन मिलेगी। पूरे पंडाल में भीड़ बड़ी खचाखच भर जाएगी। साक्षात श्री गुरुदेवाय नमः। गुरुदेव महाराज गंधक्ष समर्पयामि। श्री गुरु चरण कमलेभ्यो नमः। सुक्षेत्रो भव। वरुण भगवान आयन में कलश कुंभायन में गंगादि महानदी आयन में गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले स्नेदे करुषवं। ओम श्री वरुण भगवान आयन में कलश कुंभायन में कर कलित कपाल कुंडल दंड पाणी तरुण तिमिनीलो बाल यज्ञोपवीते कतु संप्रिया विघन विच्छेद हेतु जयति बटुकनाथ सिद्धिदा साधक। क्षेत्रपाल देवायन में क्षेत्र रक्षायत भू क्षेत्रपाल देवता सर्वग्रामस्य सुख समृद्धि यश लाभ प्राप्ति हेतु आव्यामि स्थापयामि पूजयामि क्षेत्रपालाय नमः। कंजूस तो वही बनो या तू इनको एक एक बर्फी चढ़ा देगी तो खावा तो शरीर कणके पीछे हेलो हेलो, वो कोई नानो सो टबरियो है दिवेश, वो कह मेरी मम्मी कन जानो है, वो खड़े होंगे मम्मी हाथ ऊपर कर दियो तो मेन तू। दानवेन्द्रो महाबल तेन त्वं ननामि रक्षामाचल माचल। ओम यजमानस्य रक्षासूत्रं समर्पयामि। ओम श्री वासुदेवाय नमः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। आज के हमारे इस पर्व के मुख्य मेहमान पहुंच चुके। सर्वस्तांगतोऽपि वा ये स्मरेत पुण्डरीकाक्षं शैवायाव्यहन्तर्शूचे पवित्र पुनातु मां पवित्र पुनातु मां पवित्र पुनातु मां। यजमानस्य ललाटे स्वस्ति तिलकम्। ॐ स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न सारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पति ददातु। ॐ यजमानस्य ललाटे स्वस्ति तिलकम्। ॐ गन्धक्ष समर्पयामि भूतिलकाय नमो नमः। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय स्तनोहरि। ओम पृथ्वी त्व्यादर्तालोका देवी तुम विष्णु ददा पंचधार्यं माम देवी पवित्रं कुरु चासनमधार शक्ति नमः करम भूमि नमः पृथ्वी दिव्याय नमः। पृथ्वी मंत्र से पच्छंतल कुर्मो देवता आसन पवित्र करणे विनियोग। सुमुक्षेदन्तस्ते कपिलो गजकर्णक लंबोदरस्य वित्तो विघ्नासो विनायक धूम्रकेतु गुणाध्यक्षो भालचंद्रो गजानन द्वादशी शतानि अभ्यन्तु यादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्न तस्य न जायते। वक्रतुंड महाकाय सूर्यकोटि समप्रभं निर्विघ्नं कुरु देवं सर्वकार्येषु सर्वदा। गंगणपते नमः गंगणपते नमः गंगणपते नमः। प्रधान जी अतिथियों को माला समर्पण करेंगे। सीताराम भगवान आय नमः सीताराम भगवान आय नमः। राजू भाई जी कोई यूट्यूब पर टेक्निकल आवाज गुरु शर्मा पर लाइव चल रहा है। गुरु शर्मा फेसबुक पर लाइव चल रहा है। गुरु शर्मा फेसबुक पर जो फेसबुक पर लाइव चल रहा है। ईश्वर्याय नमः गंधक्ष समर्पयामि बोधीपकाय नमः। विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्दिताय नागाननाय स्तुतियज्ञ विभूषिताय। गौरी सुताय गणनाथ नमो नमस्ते। देवी प्रपन्नाति हरे प्रसिद्ध प्रसिद्ध माता जगतोऽखिलस्य प्रसिद्ध विश्वेश्वरि पाहि विश्वं तमेश्वरी देवी चराचरस्य ज्ञानी नामपि चेतासि देवी भगवती सा बलादा कृष्ण मोहाय महामाया प्रयच्छति आदिशक्ति महाशक्ति मां भगवती अंबिके दिव्याय नमः। श्री गणेश जी महाराज एक तंत्रेण गणेश जी देवता आव्यामि स्थापयामि पूजयामि श्री गणेश अंबिकाभ्याम नमः। श्री गणेशाय नमः। ओम संकल्प ओम विष्णुवे नमः विष्णुवे नमः विष्णुवे नमः। लगन वेलायां शुभ करणे शुभ योगे शुभ लग्ने अमुक ग्रामे भोटवाड़ा ग्रामे अमुक यजमानस्य नामों यथा यथा यजमानस्य नामों यथा यथा यजमानस्य नामों सर्वग्रामस्य प्रतिनिधि रूपेण सर्व यजमानस्य नामों यथा शक्ति यथा भक्ति तथा च ओम श्री रामदेव जागरण पूर्ण फल प्राप्ति हेतु सर्वग्रामस्य सुख समृद्धि प्राप्ति हेतु यश लाभ प्राप्ति पुत्र पुत्र धन धन लाभादि लाभ प्राप्ति रोग दोष निवारण हेतु सर्व सुख शांति प्राप्ति हेतु तथा च ओम श्री गोसाई जी महाराज डालीबाई कृपा आशीर्वाद प्राप्ति हेतु तथा च ग्राम देवता पितरजी महाराज ग्राम देवता भूमियो जी महाराज तथा च लोक देवता सिद्ध जी महाराज गोगो जी महाराज तथा च ओम श्री गुरु गोरखनाथ जी महाराज कृपा आशीर्वाद प्राप्ति हेतु तथा च क्षेत्रपाल देवता कृपा आशीर्वाद प्राप्ति हेतु तथा च मावड़े धराणी कृपा आशीर्वाद प्राप्ति हेतु उपलब्ध सामग्री द्वारा पूजन अर्चन इत्यादि कर्मणा सहज करिष्ये करिष्यायां करिष्ये। ओम गण गणपते नमः गण गणपते नमः गण गणपते नमः। ओम करकलित कपाल कुंडलिदंड पाणि तरुण तिमि नीलो बाल यज्ञोपवीति कतुषम प्रिया विघ्न विच्छेद हेतु जयति बटुकनाथ सिद्धिदासाज्ञ क्षेत्रपाल देवाय नमः। हे क्षेत्रपाल देवता, आपकी कृपा से आपकी आज्ञा से हम जागरण पूजन प्रारंभ करने जा रहे हैं। आपकी कृपा से हमारे जागरण में पूजन में कोई विघ्न बाधा न आए, आप हमें शुभ आशीर्वाद प्रदान करें। क्षेत्रपाल देवाय नमः। स्वस्ति न इंद्रो। मैनपाल थोड़ा साइड है। ओम नमो सुनंताय सहस्रमूर्ते सहस्रपादाय शिशिरोर्भावे सहस्रनाम्न पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। लोक देवता श्री सिद्ध जी महाराज आय नमः। एक तंत्रेण ओम श्री गुरु गोरखनाथ जी महाराज आभ्यामि स्थापयामि पूजयामि यजमानस्य द्वारा गंध अक्षर समर्पयामि शुभ आशीर्वाद प्राप्ति हेतवे तथा च सर्वग्रामस्य सुख समृद्धि प्राप्ति हेतवे लोक देवता तथा च स्थान देवता आभ्यामि स्थापयामि पूजयामि स्थान देवाय नमः। पकड़ो एक दोनों बहुत ज्यादा। ओम सर्वमंगल मांगल्ये शिवे सर्वासाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। सर्वबाधा विनिर्मुक्तो धन्धान्य स्थानविदय मनुष्य मत प्रसादेन भविष्यति न संशय। ओम श्री डालीबाई साय नमो नमः। एक तंत्रेण डालीबाई सा आव्यामि स्थापयामि पूजयामि श्री डालीबाई आय नमः। ओम गन्धक्ष समर्पयामि नैवेद्यं नैवेद्यं नाभ्या आसीदं त्रिक्षपुंशिष्टं द्यौः समवर्तते पद्रां भूमि दिशा स्रोत्राथा लोकान् कल्पयन् श्री डालीबाई साय नमो नमः। एक तंत्रेण डालीबाई आव्यामि स्थापयामि पूजयामि श्री डालीबाई साय नमो नमः। हो गया दोनों सारा गया के बाद ठीक है। दो दो ना होते पितर दादा को पितर जी ध्यान करो भूमि जी ध्यान करो। ओम देवताभ्य पितृभ्यश्च महायोगी एव च नमः स्वाय शब्दाय नित्यमेव पितरेश्वराय नमः। धन खेड़ा धन भूमिया धन बसावनहार जते सते जहाँ बसे भूमियों जी देवदातार। हे ग्राम देवता, आपकी कृपा से आपके शुभ आशीर्वाद से हमारे गांव में से बाबा रामदेव जी महाराज का जागरण होने जा रहा है। आपकी कृपा से हमारे जागरण में कोई विघ्न बाधा न है। आपकी कृपा से सर्व कार्य सुसंपन्न हो सुसंपन्न हो। श्री पितृ जी महाराज भूमियों जी महाराज आप यहाँ स्थापयाम पूजन भूमियों जी महाराज आने पितृ जी महाराज आए में चौकी पर खा लेंगे हाथ में सारंग खोल देगी रामदेव जी को ध्यान करो। और भी बोल सारा। ओम श्री रामदेव जी महाराजाय नमः। एक तंत्रिणे राम सापीराय नमः। ओम श्री द्वारकाधीशाय नमः। श्री नारायण अवताराय नमः। ओम रामा सामायो कलयुग बेयो क्रूर अजमल जी दा लाडला हेलो सुनो जो श्री रामदेव जी महाराजाय नमः। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभंगं लक्ष्मीकान्तं कमलनयनं योग विद्यानगम्यं वंदे विष्णु भवभेणं सर्वलोकैकनाथं। ओम श्री राम सापीराय सहस। ओम श्री रामदेव जी महाराज साचा धनियाय नमः। ओम श्री रामदेव जी महाराज एक तंत्रेण आव्यामि स्थापयामि पूजयामि सर्वग्रामस्य सुख समृद्धि प्राप्ति हेतुवे यश लाभ प्राप्ति हेतुवे सर्व कार्य निर्विघ्नता संपन्न हेतुवे ग्रामस्य अन्न धन के भंडार परिपूर्ण हेतुवे रोग दोष निवारण हेतुवे कामना सिद्धि हेतुवे श्री रामदेव जी महाराज एक तंत्रेण आव्यामि स्थापयामि पूजयामि श्री राम सापीराय नमः। ओम श्री रामदेव जी महाराज चत्वारि जलेन पद्यम अर्घ्यम मुखे जल आचमनीयम सर्वांगेषु स्नानं समर्पयामि शुद्ध जल स्नानं समर्पयामि रामदेव जी महाराज। ओम श्री रामदेव जी महाराज शुद्ध जल स्नानं समर्पयामि शुद्ध जल स्नानं ते रामदेव जी महाराज वस्त्रोपवस्त्रं समर्पयामि उपवस्त्रं समर्पयामि उपवस्त्रं ते गंधक सिंदूरं तिलकं समर्पयामि रामदेव जी महाराज गंधक सिंदूरं तिलकं समर्पयामि रामदेव जी महाराज अक्षत समर्पयामि अक्षत ते पुष्पमाला समर्पयामि कामना सिद्धि हेतुवे वंश वृद्धि हेतुवे दुर्वाक्रान लोकान कृपेन श्री चते लक्ष्मी सप्तनाम भौरात्रे कृष्ण निखाण ओम में खाण सर्वलोकम में खाण हरि ओम। ओम नाभ्या आसीनं परीक्षगुं श्रेष्ठं यौहौ समवर्तनय पद्भ्यां भूमिदिश वस्तु मे गोविंदम ऋतुफलं समर्पयामि ऋतुफलं ते जल आचमनीयं समर्पयामि मुक्षुदार्थे लौंग इलायची पूंगी फल तांबूलं समर्पयामि कामना सिद्धि हेतुवे मुक्षुदार्थे लौंग इलायची पूंगी फल तांबूलं समर्पयामि द्रव्य दक्षिणा समर्पयामि रजत में स्वर्ण में ताम्रपात्र में द्रव्य दक्षिणा समर्पयामि अनेन कृतेन गंधक्ष समर्पयामि नाना सुगंधि पुष्पाणि यथा कालोद्भवानि च पुष्पांजलि मया दत्ते गृहाणां परमेश्वर एक तंत्रेण श्री रामदेव जी महाराज मंत्र पुष्पांजलि समर्पयामि। बोलिए राम सापीर की जय, रामदेव जी महाराज की जय, गोसाई जी महाराज की जय। श्री गुरु चरण कमलेभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर् साक्षात परम ब्रह्म तस्मै श्री गुरुवे नमः। श्री गुरुदेव महाराज गोसाई जी महाराज आय नमः। एक तंत्रेण श्री गुरु चरण कमलेभ्यो नमः। बोले गोसाई जी महाराज की जय। कोई पूरी होगी 4 5 वालों। वक्षस्थले कौस्तुभं नासाग्रे वरमोतिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि नीलाम्बुज श्यामल कोमलाङ्गं सीता समारोपित वाम भागं पाणो महासायक चारु चापं नमामि रामं रघुवंशनाथं। नाना सुगंधे पुष्पाणि यथा कालोद्भवानि च पुष्पांजलिर्मया दत्ते गृहाणां परमेश्वर एक तंत्रेण रामदेव जी महाराज मंत्र पुष्पांजलि समर्पयामि। बोलिए राम सापीर की जय, गोसाई जी महाराज की जय, ग्राम देवताओं की जय, स्थान देवताओं की जय। रिया शर्मा पहुंच चुके हैं, स्वागत आपका रिया जी। श्री बाबा रामदेव सेवा समिति भोटवाला की तरफ। कृपया तालियां बजाओ। छोटी सी गायक कलाकार रिया शर्मा थाने मधुर मधुर शब्दों आज रिझावेगी बाबा ने। और सिकंदर सागर जी भी पहुंच गया और अपने गांव की बड़ी जोर की रिवाज है, बाहरों आए मेहमाना को आप जोरों ताली बजा के स्वागत करा। बजा दो कृपया तालियां। रिया शर्मा खातर एक बार ताली थाने और बजानी पड़ेगी। बार वाला मेहमान नाम बता दिया, हमारे गांव का बहुत सुख है, एक बार क्यों बजानी पड़ेगी?